श्रीमद्रामायणे बालकांडे षट्षष्टितमः सर्गः। ततः प्रभाते विमले कृतकर्मा नराधिपः विश्वामित्रं महात्मानं आजुहावस राघवम्। तमर्चयित्वा धर्मात्मा शास्त्रदृष्टेन कर्मणा राघवौ च महात्मानौ तदा वाक्यमुवाचः। भगवन् स्वागतं तेस्तु किं करोमि तवानघ भवानाज्ञापयतु माम् आज्ञाप्यो भवता ह्यहम्। एवमुक्तः स धर्मात्मा जनकेन महात्मना प्रत्युवाच मुनिर्वीरं वाक्यं वाक्यविशारदः। पुत्रौ दशरथस्येमौ क्षत्रियौ लोकविश्रुतौ द्रष्टुकामौ धनुश्रेष्ठं यदेतत्त्वयि तिष्ठति। एतद्दर्शय भद्रन्ते कृतकामौ नुपात्मजौ दशनादस्य धनुषः यथेष्टं प्रतियास्यतः। एवमुक्तस्तु जनकः प्रत्युवाच महामुनिं श्रूयतामस्य धनुषः यदर्थमिह तिष्ठति। देवरात इति ख्यातः निमेषष्ठो महीपतिः न्यासोऽयं तस्य भगवन् हस्ते दत्तो महात्मना। दक्षयज्ञवधे पूर्वं धनुरायम्य वीर्यवान् रुद्रस्तु त्रिदशान् रोषात् सलीलमिदमब्रवीत्। यस्मात् भागार्थिनो भागान् नाकल्पयत मे सुराः वराङ्गाणि महार्हाणि धनुषा शातयामि वः। ततो विमनसः सर्वे देवा वै मुनिपुङ्गवा प्रसादयन्ति देवेशम् तेषां प्रीतो भवद्भवः। प्रीतियुक्तः स सर्वेषां ददौ तेषां महात्मनां तदेतद्देवदेवस्य धनुरत्नं महात्मनः। न्यासभूतं तदान्यस्तम् अस्माकं पूर्वके विभो। अथ मे कृशतः क्षेत्रं लाङ्गलादुत्थिता मया क्षेत्रं शोधयता लब्धा नाम्ना सीतेति विश्रुता। भूतलादुत्थिता सा तु व्यवर्धत ममात्मजा वीर्यशुल्केति मे कन्या स्थापितेयमयो निजा। भूतलादुत्थितां तां तु वर्धमानां ममात्मजां वरयामासुरागम्या राजानो मुनिपुङ्गवा। तेषां वरयतां कन्यां
सर्वेषां पृथिवीक्षिताम् वीर्यशुल्केति भगवन् न ददामि सुतामहम्। ततः सर्वे नृपतयः समेत्य मुनिपुङ्गवा मिथिलामभ्युपागम्य वीर्यजिज्ञासवस्तदा। तेषां जिज्ञासमानानां वीर्यं धनुरुपाहृतं नसे कुर्ग्रहणे तस्या धनुषस्तोलनेऽपि वा। तेषां वीर्यवतां वीर्यम् अल्पं ज्ञात्वा महामुने प्रत्याख्याता नृपतयः तन्निबोध तपोधन। ततः परमकोपेन राजानो मुनिपुङ्गव न्यरुन्धन् मिथिलां सर्वे वीर्यसन्देहमागताः। आत्मानमवधूतं ते विज्ञाय नृपपुङ्गवाः रोषेण महताविष्टाः पीडयन्मिथिलां पुरी। ततः संवत्सरे पूर्णे क्षयं यातानि सर्वशः साधनानि मुनिश्रेष्ठ ततोऽहं भृशदुःखितः। ततो देवगणान् सर्वान् तपसाहं प्रसादयं ददुश्च परमप्रीताः चतुरङ्गबलं सुराः। ततो भग्नानृपतयः हन्यमानादिशो ययुः अवीर्या वीर्यसन्दिग्धाः सामात्याः पापकर्मणः। तदेतन्मुनिशार्दूला धनुः परमभास्वरम् रामलक्ष्मणयोश्चापि दर्शयिष्यामि सूरता। यद्यस्य धनुषो रामः कुर्यादारोपणं मुने सुतामयो निजां सीतां दद्यां दाशरथेरहम्। इति श्रीमद्रामायणे बालकाण्डे षट्षष्टितमः सर्गः सम्पूर्णः।